नमस्काराः सुहृदः सिद्धान्तकौमुद्याः वादिप्रकरणे अद्य षट्चत्वारिंशदधिकशततमे पाठे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे स्यन्दुप्रस्रवणे इति धातोः सर्वेषु लकारेषु सर्वाणि रूपाणि निगदितानि। तत्र केभ्यश्चित् उपसर्गेभ्यः परस्य स्यन्दतेः सकारस्य षत्वं विकल्पेन विधातुं सूत्रमस्ति, तत् उपन्यस्यते। अनुविपर्यभिनिभ्यः स्यन्दतेरप्राणिषु। सूत्रेऽस्मिन् त्रीणि पदानि सन्ति। अनुविपर्यभिनिभ्यः इति पंचमी बहुवचनान्तम्, स्यन्दते इति षष्ठी एकवचनान्तम्, अप्राणिषु सप्तमी बहुवचनान्तम्। किं भवति अनेन सूत्रेण? स्यन्दतेः सकारस्य षत्वं भवति। कथम अर्थो जायते? सहेः साडः सः इति सूत्रात् षष्ठ्यन्तं सः इति पदम् अनुवर्तनीयम्। तस्य अर्थः सकारस्य। अपदान्तस्य मूर्धन्यः इत्यत्र मूर्धन्यः इति अधिकृतम्। तो सकारस्य मूर्धन्यः षकारादेशः, दन्त्यस्य सकारस्य स्थाने मूर्धन्यः षकारः आदेशो भवति। कस्य भवति? स्यन्दतेः, स्यन्द धातोः अवयवस्य। स्यन्दतेः इति षष्ठी अवयव षष्ठी। कस्य स्यन्दतेः? उक्तम् अनुविपर्यभिनिभ्यः, एतेभ्यः उपसर्गेभ्यः परस्य। अनु वि परि अभि नि एते पंच सन्ति उपसर्गाः। एतेभ्यः उपसर्गेभ्यः परः यः स्यन्द धातुः, तस्य अवयवः यः सकारः, तस्य षत्वं मूर्धन्यादेशो भवति। कदा भवति? अप्राणिषु, प्राणिभिन्न कर्तृषु षत्सु। स्यन्दतेः कर्ता अप्राणी यदि भवति तदा भवति षत्वम्। अप्राणिषु इत्यत्र पर्युदाशः अस्ति। न प्राणी अप्राणी, तेषु अप्राणिषु पर्युदाश फलं वक्ष्यति अत्रैव सूत्रे ग्रंथकारः स्वयमेव। तर्हि सूत्रस्य अस्य अर्थः संजातः एभ्यः परस्य। एभ्यः अर्थात् अन्वादिभ्यः उपसर्गेभ्यः परस्य अप्राणी कर्तृकस्य, प्राणी भिन्नः कर्ता यस्य, तादृशः यः धातुः स्यन्द धातुः, तस्य स्यन्दतेः सस्य, स्यन्द धात्ववयवस्य सकारस्य स्थाने शो उवा स्यात्, षकारादेशो विकल्पेन भवति। वा इति पदं कुतः आगतम्? शिवादीनां वाड्व्यवायेपि सूत्रम् अग्रे आगमिष्यति। अस्मात् सूत्रात् पूर्वम् अष्टाध्याय्यां वर्तते शिवादीनां वाड्व्यवायेपि। तत्र वा इति पदम् अस्ति, तत्पदम् अत्र अनुवृत्तम्। अतः अयं षकारादेशः विकल्पेन भवति। पक्षे दन्त्यः अपि सकारः अवतिष्ठते। उदाहरणं दातव्यम्। उदाह्रियते अनुष्यन्दते
अनुस्यन्दते वा जलम। उभयम दत्तम उदाहरणम। षकारादेश पदपि अषकारादेश रहितम अपि द्वयम अपि उदाहरणं प्रदत्तम। अनु इति उपसर्गः अस्ति, तस्मात् परः स्यन्दते इत्यत्र स्यन्द धातोः अवयवः सकारः अस्ति दन्त्यः। कर्ता अस्ति किम जलम। जलम इति अप्राणी प्राणी भिन्नम। प्राणी भिन्नम यज्जलम तत्कर्तृकम। यह तत्कर्तृकः यह स्यन्द धातुः तस्य स्यन्दते सकारस्य षत्वं विकल्पेन भवति। अनेन सूत्रेण किमस्ति सूत्रम्? अनुविपर्यभिनिभ्यः स्यन्दतेरप्राणिषु। मूर्धन्यादेशे अनुष्यन्दते जलम् इति रूपम्, मूर्धन्यादेशाभावे अनुस्यन्दते जलम् इत्यपि रूपम्। द्विविधोऽपि प्रयोगः भवितुम् अर्हति। अप्राणिषु इति किम्? पदकृत्यं दीयते। सूत्रे अप्राणिषु इति पदं किमर्थं दत्तम् अस्ति? तस्य पदस्य प्रयोजनं किम्? अर्थात् प्रत्युदाहरणम् अपि देयम्। कुत्र न भवति अयं षत्वादेशः वैकल्पिकः। उच्यते अप्राणिषु इति किम्? अनुस्यन्दते हस्ति। हस्ति अयं प्राणी वर्तते। तत्कर्तृको धातुः अस्ति, अत्र स्यन्द धातुः। अतः तस्य अनु इति उपसर्गात् परस्यापि सकारस्य षत्वं न भवति, मूर्धन्यादेशो न भवति। एकमेव रूपम् अत्र भवति, अनुस्यन्दते हस्ति इति। अप्राणिषु इति पर्युदासान् मत्स्योदके अनुष्यन्देते इत्यत्रापि पक्षे षत्वं भवत्येव। अप्राणिषु इत्यत्र पर्युदासः वर्तते। न प्राणी अप्राणी समस्तोस्ति नय प्रायेण यत्र नय समस्तो भवति तत्र पर्युदासार्थको भवति। तद् भिन्नस्य ग्रहणं भवति पर्युदासे। प्रसज्य प्रतिषेधे तु वाक्य भेदो भवति। असमर्थ समास कल्पना कर्तव्या भवति। अतः तत्र गौरवात् असमर्थ समास कल्पनायां वाक्य भेदे च गौरवात् पर्युदास एव आश्रयणीयः। न प्राणी इति अप्राणी तेषु अप्राणिषु। अर्थः कहा जाता है प्राणी भिन्न कर्तृकस्य धातोः। यत्र प्राणी च अप्राणी च उभावपि कर्तारौ स्तः तत्र किं भविष्यति? तत्र षत्वं भवेन्न वा? अयं प्रश्नः। तस्य मनसि स्थितस्य प्रश्नस्य उत्तरं दत्तं ग्रन्थकारेण अप्राणिषु इति पर्युदासात्। मत्स्योदके अनुष्यन्देते तादृशम् उदाहरणम् अस्ति, यत्र कर्ता प्राणी अपि वर्तते अप्राणी अपि वर्तते। मत्स्योदके मत्स्यश्च उदकं च ते मत्स्योदके। मत्स्यः प्राणी अस्ति, उदकं अप्राणी अस्ति। तौ कर्तारौ स्तः। अतः अत्र प्राणी अपि कर्ता अस्ति अप्राणी अपि कर्ता अस्ति। तर्हि सकारस्य षत्वं भवेत् न वा भवेत् इति प्रश्नस्य उत्तरम् अस्ति यतो हि अप्राणिषु इति पदे पर्युदासः अस्ति। अतः पदस्य अर्थो भवति अप्राणी कर्तृकस्य इति। यतो हि अत्र अप्राणी अपि कर्ता अस्ति प्राणी अपि कर्ता अस्ति, तर्हि
अप्राणी कर्तृकत्वं त अत्र अस्ति एव। यथा कश्चन प्रासादेपि वसति उपरितले, भूमौ अपि वसति अधस्तले, तस्य ग्रहणं प्रासादवासी ग्रहणेनापि भवति, भूमिवासी ग्रहणे नापि भवति। यह केवलं भूमौ वसति, तस्य केवलं भूमिवासी ग्रहणेन ग्रहणं भवति, न प्रासादवासी ग्रहणेन ग्रहणं भवति। यह केवलं प्रासादे वसति, तस्य ग्रहणं प्रासादवासी ग्रहणे नैव भवति, भूमिवासी ग्रहणेन न भवति। यस्तु पुनः भूमौ अपि वसति प्रासादेपि वसति, तस्य ग्रहणं भूमिवासी ग्रहणे नापि भवति, प्रासादवासी ग्रहणे नापि भवति। तथैव यस्य धातोः प्राणी अपि कर्ता अस्ति, एकस्मिन्नेव प्रयोगे अप्राणी अपि कर्ता अस्ति, स धातुः अप्राणी कर्तृकः संजात एव, अतः अप्राणी कर्तृकत्वात्। परिदाश पक्षे अयमेव अर्थः, प्राणी भिन्न कर्तृकस्य धातुः। अप्राणी कर्तृकत्वस्य अक्षतत्वात् तत्र षत्वं भवत्येव। षत्व विधाने न कापि बाधा न कापि अनुपपत्तिः। अतः मत्स्योदके अनुष्यन्देते अत्र षत्वं भवति विकल्पेन। मूर्धन्य षकार विशिष्टम अपि रूपम अनुष्यन्देते पक्षे मूर्धन्यादेशाभावे दन्त्य सकार विशिष्टम अपि रूपम भवितुम अर्हति अनुष्यन्देते इति। यदि अत्र पर्युदासो न स्यात् अपितु प्रसज्य प्रतिषेधः स्यात् तदा अर्थो जायेत सूत्रस्य प्राणी कर्तृकस्य तु न भवति। अभ्यादिभ्यः अन्वादिभ्यः परस्य स्यन्दतेः सकारस्य षत्वं भवति, किन्तु प्राणी कर्तृकस्य न भवति। तदा अत्र यत्र प्राणी अपि कर्ता अप्राणी अपि कर्ता तत्र प्राणी कर्तृकत्वम् अस्ति, अतः प्राणी कर्तृकत्व सत्वात् अत्र षत्वं न भवेत्, प्रसज्य प्रतिषेधे न भवेत्, पर्युदाशे तु भवति अप्राणी कर्तृकत्वस्य विद्यमानत्वात्। स्पष्टतया अवगतः अर्थः अप्राणिषु इति पदे यतो हि पर्युदाशः अस्ति, तेन सूत्रस्य अर्थो भवति अप्राणी कर्तृकस्य, अर्थात् प्राणी भिन्न कर्तृकस्य स्यन्दतेः सस्य षत्वं। यत्र प्राणी अपि कर्ता प्राणी भिन्नः अपि कर्ता तत्रापि प्राणी भिन्न कर्तृकत्वम् अस्ति, अतः तस्मात् कारणात् षत्वं भवति। यदि प्रसज्य प्रतिषेधः स्यात् तदा अर्थः स्यात् प्राणी कर्तृकस्य तु न भवति, तदा प्राणी कर्तृकत्वे अप्राणी कर्तृकत्वे च सति प्राणी कर्तृकत्वम् अस्ति एव, अतः तदा षत्वं न स्यात्। तर्हि सूत्रस्य अर्थः अपि संजातः, उदाहरणम् अपि दत्तं प्रत्युदाहरणम् अपि दत्तं। किंच यत्र प्राण्यप्राणी कर्तृकत्वं तत्रापि षत्वं भवति इत्यपि समाहितम्। एवं च स्यन्दु धातोः विषये सर्वाणि रूपाणि सर्वे प्रयोगाः सम्यक्तया ग्रंथकारेण प्रतिपादिताः भवतां पुरस्तात् उपस्थापिताः। इतः अग्रे सरामः। अग्रे धातुरस्ति कृपु सामर्थ्ये, अयमपि उदित अस्ति स्यन्दुवत्। उदित धातुः वर्तते कृप धातुः, सामर्थ्ये अर्थे वर्तते क्षमी भवने। अक्षमः क्षमः भवति इति
सामर्थ्यवान भवति। कृप धातु लघु पदः वर्तते, उपधायां ऋकारः लघु वर्तते, तस्य शबादिषु प्रत्ययेषु गुणयोग्येषु परतः ऋकारस्य गुणो भवति। ऋकारस्य गुणे पुरण रपरः इति रपणेन और आदेशो भवति। तदा लटि लटः स्थाने प्रथम पुरुषैक वचने तादेशे शपि कृते अनुबंध लोपे कृप अ त टे त्वे कृप अ ते शपि परे धातु उपधाया ऋकारस्य पुगन्त लघुपदस्य च इति गुणेर परत्वे कर्प ते कर्प अकर्प कर्प ते इति रूपे संजाते अग्रे उच्यते रेफस्य लकारादेश विधानार्थम सूत्रम। कृपो रो लह आपाततः प्रतीयते प्रथम दृष्ट्या यत् अत्र सूत्रे त्रीणि पदानि स्युः कृपः रः लह इति, परन्तु अत्र त्रीणि पदानि न सन्ति अपितु चत्वारि पदानि सन्ति। यतो हि व्याख्यायते आचार्येण कृप उ रः लह इति छेदः। कृपो इत्यत्र कृप उः एवं विच्छेदः कर्तव्यः, पदच्छेदः कर्तव्यः। कृप इति पृथक् पदम्, उः इति पृथक् पदम्। कृप इत्यत्र कापि भक्तिः उच्यते कृप इति लुप्त षष्ठीकम्, षष्ठी विभक्तिरस्ति, सा च षष्ठी सौत्रत्वात् लुप्ता दृश्यते। कृप अर्थात कृपस्य अथवा कृपः पकारान्तः गृह्यते तर्हि कृपः, आकारान्तः गृह्यते तर्हि कृपस्य इति वक्तव्यम्। षष्ठी लुप्ता वर्तते, षष्ठ्याः लोपानन्तरं कृप इति पदम् अस्ति, तर्हि अकारान्तः एव ग्राह्यः। कृप इत्यस्य अर्थः कृपस्य। अग्रे वर्तते उः, उः इति ऋणि इति प्रातिपदिकस्य षष्ठ्येक वचने रूपम् पुरणरपरः इतिवत्। पुरणरपरः इत्यत्रापि ऋणि इत्यस्य षष्ठ्येक वचने रूपम् अस्ति। ऋणि इति त्रिंशतः संज्ञा इत्युक्तं तत् स्थाने ऋणिकारस्य स्थाने उः इत्यत्र का विभक्तिः अस्ति, ऋणि इति प्रातिपदिकात् षष्ठी विभक्तिरस्ति, अत्रापि तथैवास्ति। उः अर्थात ऋणिकारस्य। अग्रे अस्ति रः, रः शब्दस्य षष्ठ्येक वचने रूपं रः अर्थात रेफस्य। ततः अग्रे अस्ति लः, इदं प्रथमैक वचनम् आदेश बोधकम, लः अर्थात लकारादेशः। अत्र च सूत्रे वाक्यद्वयं विधीयते। कृपः रः लः इति एकं वाक्यम्, अद्वितीयं वाक्यं कृपः उः रः लः। वाक्यद्वयं कथं भविष्यति, आवृत्त्या। केषाम् आवृत्तिः कर्तव्या, कृपः रः लः इति त्रयाणाम् अपि पदानाम् आवृत्तिः कर्तव्या। त्रिषु पदेषु आवर्तितेषु एकं वाक्यं भवति कृपः रः लः। अर्थः स्पष्टः। कृप धातोः अवयवः यः रेफः गुणे कृते, ऋकारस्य गुणे रप्रत्वे च कृते कर्प इति रूपं जायते कृप धातोः। तत्र यः रेफः सः कस्य अवयवः, कृप धातोरेव।
कृप धातो अवयवः यः रेफः तस्य रेफस्य स्थाने लः लकारादेशो भवति। यथा कर्पते इति रूपम् उक्तम् तत्र कर्प इत्यत्र कृप धातोः अवयवः यः रेफः तस्य रेफस्य स्थाने लकारादेशे कृते रूपं जायते कल्पते। एवं च लटि रूपाणि भवन्ति कल्पते कल्पेते कल्पन्ते कल्पसे कल्पेथे कल्पध्वे कल्पे कल्पावहे कल्पामहे। इदानीं लृटि लृप धातोः लृटि लकारे प्रथम पुरुषैकवचने आत्मनेपदे तादेशे तस्य स्थाने एषादेशे शकारस्य इत्संज्ञायां लोपे कृप ए धातोः द्वित्वे कृप कृप ए पूर्वस्य अभ्यास संज्ञायाम अभ्यासे उरत इति अत्वेर प्रत्वे हलादिशेषे क कृप ए। अत्र कृप धातोः अवयवस्य ऋकारस्य प्राप्तस्य गुणस्य निषेधो भवति। असंयोगात् लिट् कित् इत्यनेन लिडादेशस्य कित्वात् असंयोगात् परः अपित् लिट् किद् भवति। आत्मनेपदे तु सर्वेपि लिडादेशाः अपितः एव सन्ति सर्वे कितः सन्ति। असंयोगात् परत्वात् कित्वात् गुण निषेधे जाते च कृप ए अभ्यासे ककारस्य चुत्वे चकारादेशे चकारस्य चर्त्वे चकारे च कृप ए इति रूपम् अस्ति। अत्र तु रेफः नास्ति तेन प्रथम वाक्येन कृपः रः लः कृपधात्वयवस्य रेफस्य लकारादेशो भवति इति वाक्येन तु लत्वं भवितुं नार्हति। अतः अत्र ऋडि इत्यस्य लृ इति रूपं प्रापयितुं वाक्यान्तरं विधीयते। किं तत् कृपः उहु रः लः अस्मिन् वाक्ये चत्वारि पदानि। कृपः कृप धातोः अवयवस्य उहु ऋडिकारस्य अत्र उहु ऋडिकारस्य इत्यत्र या षष्ठी सापि अवयव षष्ठी न तु स्थान षष्ठी। रः लः इत्यत्र र शब्दस्य ल शब्दस्य च गौण्यावृत्त्या अर्थो भवति र सदृशः ल सदृशः। उहु इत्यस्य अर्थो भवति ऋडिकारस्य अवयव सदृशः। यः रः रेफ सदृशः अवयवः तस्य स्थाने लः लकार सदृशावयवो भवति। ऋडि इति वर्णे यः रेफ सदृशः अवयवः तस्य अवयवस्य स्थाने लकार सदृशः अवयवः आदेशो भवति। तेन आदेशेन ऋडि इत्यस्य लृ इति रूपत्वम् आयाति। च कृप ए इति वर्तते अत्र कृप धातोः अवयवः यः ऋडि वर्णः तस्य अवयव सदृशः इव यः रेफः वस्तुतः अवयवो न किन्तु अवयव सदृशः तस्य रेफस्य स्थाने लकार सदृशः आदेशो भवति। आदेशे कृते किं रूपं जायते ऋडि इत्यस्य स्थाने लृ इति रूपं जायते। तेन चकृप इत्यस्य चक्लिप इति रूपं जातम्। तत्र प्रत्ययेषु युक्तेषु रूपाणि भवन्ति चक्लिपे चक्लिपाते चक्लिपीरे चक्लिपिषे चक्लिपाथे चक्लिपिद्वे चक्लिपे चक्लिपिवहे चक्लिपिमहे। उदित्वात् बलाद्यार्धातुकस्य इड् विकल्पेन भवति। यत्र यत्र इट् मध्यम पुरुषैकवचने मध्यम पुरुष
बहुवचने उत्तम पुरुष द्विवचने बहुवचने च तत्र द्वितीयम् इदभाव वत् रूपम अपि बोध्यम। मध्यम पुरुष एक वचने इति सति चक्लृपिषे इदभावे चक्लृप्से एवं बहुवचने चक्लृपिद्वे चक्लृप्द्वे इदभावे पकारस्य जस्त्वेन बकारो भवति। वही प्रत्यये इति चक्लृपि वहे इदभावे चक्लृप वहे एवमेव बहुवचने चक्लृपि महे चक्लृप महे एतानि रूपाणि भवन्ति लिटि लकारे। तत्र कानिचन रूपाणि उक्तानि कल्पते इति लटि चक्लृपे लिटि प्रथम पुरुषैक वचने चक्लृपिषे चक्लृप्से मध्यम पुरुषैक वचने रूपद्वयम् इत्यादि स्यन्दिवत् यथा स्यन्दु धातोः रूपाणि तथैव अस्य धातोः रूपाणि जातानि। किम् अग्रे भवतु अत्रैव विरामः कर्तव्यः तर्हि अत्रैव विरम्यते। ओम शांति शांति शांति।